दिवाकर महाभागा। जी स्वामी। ये भवतां महर्गण गणनया जी उदय घटिका तिथि और दिन तिथि नित्या तत्वदिनम इत्यादीनां गणना सम्यक् भवति अथवा वैषम्यं समायाति। वारः तु समीचीनः। वारः समीचीनं स्यात् किन्तु तिथि नित्या इत्यादि उदय घटिका नहीं उदय नाथवासरः घटिका नाम अस्माभिः उदय घटिका। नाथवासरः अपेक्षते। जी तो यदि न भवति तर्हि न भवति। अस्माभिः तो यथावत् क्रमः यथा अन्यत्र कस्मिंश्चित् पञ्चाङ्गे वर्तते द्वितीया यद्वा कास्याः जी तमेव यथावत् आसाद्य अग्रे जी गण्यते। गणना तदनुसारी एव भविष्यति। जी यतोहि तस्य कश्चित् प्रयोजनं तु न भविष्यति। जी परन्तु बनारस्तः तेषां वेद्यष्टाङ्ग बहु स्खलत्याः प्राप्यते। सन्ति येषां पाठे येषां तत्र तिथिः वारः तत् सम्यक् तस्य निर्णयः सम्यक् न कृतम्। तथापि तमेव अर्गणक्रमः येषामेव तेषां एकवारं गणनं समीचीनं नास्ति। यतोहि अर्गणस्तु एक एव भवितव्यः। जी तिथिनित्या दिननित्या नाथवासरः वरः किं येषां नाथवासरः और उदयघटिका एतेषां जी क्रमे वैषम्यं न भवितुमर्हति। वैषम्यं प्राप्यते। यदि वैषम्यं प्राप्यते तर्हि अस्माकं प्रयोजनं न सेत्स्यति प्रयोजनम्। चैत्रप्रतिपदाम् आरभ्य यदि हिन्द्यां भाषणस्य आज्ञा अस्ति तर्हि वदामि। हिन्द्याम् अपि उच्यते। चैत्रप्रतिपदाम् आरभ्य अग्रे अस्माभिः सारगण प्रदन जो किया है ना इन लोगों ने, जी वो ठीक नहीं है। और उनके ही अहरगण पर भी अच्छा अगर इन चीजों का हम साधन करें तो वो भी ठीक नहीं आते। तो तर्हि हमारा दरअसल दरअसल ये द्वापर का जहाँ अंत हुआ, अंतिम जी दिन जो द्वापर का था, हाँ जी अंतिम दिन वाले अगर उसको उसके रूप में अगर वहाँ स्थापित किया जाता जी अग्रिम में संस्कार देने के लिए हम्म कि भाई अंतिम द्वापर के दिन जो थी वो तिथि नित्या ये थी, जी तो कलयुग का जहाँ से प्रारंभ हुआ तो वहाँ पर वो उसको सूत्र के द्वारा स्थापित किया जा सकता था। तत्र अब इसके लिए एवं कोई वर्तते विशेष सूत्र तो बना नहीं। श्रूयताम्। जी द्वापरान्ते द्वापरस्य अन्तिमे दिवसे जी कलि आगमनम् आरभ्य द्वापरस्य अन्ते यद्दिनं भगवान् श्रीमद्भागवतानुसारी द्वारकां विहाय प्रभासक्षेत्रं प्रति गतः जी तद्दिनं कलिरायातः तद्दिनं द्वापरान्तं। पंचमे अहनि प्रभासक्षेत्रे भगवतः परलोकगमनम् अभूत् स्वलोकगमनम्। अस्य जी अन्तराले पञ्चदिवसानां व्यवधानं भवति। तस्य जी गणना भवति अहर्गणं न उदयघटिका। जी तो अस्मिन् उदयघटिकायां यदि केवलं भवता गतकलि अब्दाः जी और गतकलि अब्दाः अर्थात 5,000
ये द्वाविंशत् कति सन्ति कृष्णन् महाभाग? गतकलि अब्दाः कति सन्ति? 5,000 द्वाविंशत् 1,112 इत्येनं दिनसंख्यया 65,300 भुक्त्वा यदवशिष्यते अस्मिन् चैत्र प्रतिपदायां गतकलि अब्दाः कति भविष्यन्ति? तस्मिन् वर्षदिवसेभ्यः भुक्त्वा यदवशिष्यते तमहरगणं प्रमाणीकरिष्यामः। तस्य अग्रे यत् एकैकं घटिका कतिचित् फलं यावत् उत्तरोत्तर वृद्धिर्भवति तम् उपेक्ष्य कति भविष्यति इति ततः आरभिष्यामः। भवद्गणनया तु 1,000 त्रिमासाधिकं व्यवधानं भवति। नहीं, त्रिमासाधिकं नहीं, वर्षत्रयाधिकं 1271 के लगभग दिन डिफरेंस आ रहा है जो उनका। हाँ क्यों दिवाकर जी आपका और इस केवलम गतकलि अब्दान एक वर्षाब्देभ्यः भुक्त्वा अवशिष्टं 88,70,000 कतिचित् दिनानि भवन्ति। तान् अनुसृत्य वयम् अन्यत्र पञ्चाङ्गस्य गणना भविष्यति। चैत्र प्रतिपदाम् आरभ्य अस्मिन् भवतां संस्थानस्य कृते तु निर्मीयते जी। यावत् गतकलि अब्दाः तेभ्यः गतकलि दिनानि इति गणनां कृत्वा स्वकीय पञ्चाङ्गे अवशिष्टं तया रीत्या साधयिष्यामः। अस्माकं पञ्चाङ्गे कलेर्गताब्दाः ये गृह्यन्ते तेषु गताब्देषु यत् सावन दिनानि आयान्ति तत्तु मया लिखितानि। अब 1,000 दिनों का अंतर कहाँ से आ रहा है? तो ये तो उन्हीं के हरगण में कोई दोष है। अच्छा ये एभ्यः यद् घटिका प्रतिदिनं यद् घटिका फल कला विकला अंशकला इत्यादीनां उत्तरोत्तरं वृद्धिः भवति तद् न गणितं, तद् न स्वीकृतं। जी। मम पार्श्वे एकस्मिन् तन्त्रराजतन्त्रे सर्वेषां 4,32,000 कली वर्षाणां दिनानि कति सन्ति इत्यस्य गणना वर्तते। यदि तेन कश्चित् साहाय्यं भवति ततः दीयताम्। जी। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधुतविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं पटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। शिष्यादिलक्षणं आचार्यस्य लक्षणं मंत्राणाम् उपदेशः तदनन्तरं किमासीत् ऐरोज्ञसंहितायाम् इदानीं विंशोऽध्यायः चलति किम्? विंशोऽध्यायः मंत्र ततः परादिभावस्थान् मंत्रनाथान् सनातनान् तेनैव क्रमयोगेन तनुस्ताः विसृजेत् पुनः इत्यनेन न्यासादि प्रसंगः आसीत्। हस्तदेहादिन्यासो यावत् पूर्वम् उदाहृतम् तासु प्रवेश्य चात्मानं पुनर्न्यासं समाचरेत्। क्रमयोगेन तनुस्ता विसृजेत पुनः तेनैव विसृजेत् ततः परादिभावस्थान्
मंत्रनाथान् सनातनान् तेनैव क्रमयोगेन यद्वा चक्रयोगेन तनुस्ता विसृजेत् पुनः तासु प्रवेश्य चात्मानं पुनर्न्यासं समाचरेत्। तदनन्तरं तत् एकैकं स्थूल सूक्ष्म कारण पर इत्यादि शरीरात् अतीतः भूत्वा तदनन्तरं तासु प्रवेश्य आत्मानं प्रवेश्य एकवारं स्थूल शरीरं यथा किम् अस्मात् अन्नमयकोशात् समुत्क्रम्य किं वर्तते अन्नमयकोशं अन्नमय ये पंचकोश उच्यते न पंचकोशे अन्न अन्न अन्नमय प्राणमय विज्ञानमय ने मनो मनो अन्नमय कोशम समुत्क्राम्य अन्नमय अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमय नहीं अन्नमय कोशम समुत्क्रम्य प्राणमय कोशम समुत्क्रम्य इति पाठः वर्तते वर्तते समुत्क्रम्य तो पूर्वतरम त्यक्त्वा स्थूल शरीरं समुत्क्रम्य सूक्ष्मे प्रविशेत् सूक्ष्म परित्यज्य तनुः ता विसृजेत् पुनः तत्र विसर्गः परित्यागः तत्र परित्यागेन तस्य तम् अतिगच्छेत् तस्मात् अतीतः भूयात् स्थूलात् सूक्ष्मे सूक्ष्मात् परे और परात् तदनन्तरं प्रवेश्य यत् कारणं यद्वा दिव्यशरीरं वर्तते तेन शरीरेण पुनः प्रवेश्य आत्मानं प्रवेश्य पुनः न्यासं समाचरेत्। न्यासः पूर्वं यत् हस्तदेह करांग करादि हृदयाङ्गन्यासः यत् प्रोक्तं तं पुनः तद्वत् समाचरेत् यावत् पूर्वम् उदाहरता नासो यावत् पूर्वं न्यासः यथा पूर्वतरेषु अस्य अध्याये न्यास प्रकरणे प्रोक्तं तं पुनः दीक्षा समय अत्र दीक्षा प्रसंगः चलति दीक्षा समय शिष्यावेक्षणम् अथ मंत्रतनुरुदिभ्यो मंत्रात्मा मंत्रसारथिः विष्णुसंकल्पजं रूपं वहन् सौदर्शं वपुः नेत्रैः शिष्यमवेक्षेत वन्यर्गेन्दुमयैः क्रमात्। अत्र दृग्दीक्षा इत्यस्य विधानं वर्तते। आत्मानं एभ्यः प्राक्तनेभ्यः मंत्रेभ्यः और तत् शरीरादि शोधन पूर्वकं तदनन्तरं न्यासं विधाय आत्मानं मंत्रसारथिः मंत्रस्य यः सारथिर्भवति मंत्रात्मा मंत्रसारथिः विष्णुसंकल्पजं रूपं विष्णुसंकल्पजः सुदर्शनचक्रं तद्रूपं वहन् आत्मानं सुदर्शनात्मकत्वं स्वात्मनः भावयन् सौदर्शनं वपुः वहन् नेत्रैः शिष्यमवेक्षेत यथा भगवता आविष्टः तैः त्रिभिः नेत्रैः अर्थात प्रमात्र प्रमाण प्रमेयात्मकैः वन्यर्गेन्दुमयैः नेत्रैः क्रमात् आदौ वन्यनेत्रे शिष्यस्य स्थूलं शरीरं परिशोध्य अर्गमये नेत्रे शिष्यस्य सूक्ष्म शरीरं परिशोध्य चंद्र इंदुमयेन नेत्रेण शिष्यस्य कारणं शरीरं परिशोध्य शिष्यम् अनुगृह्णीयात्। शिष्यावेक्षणम् अस्य दृग् दीक्षा यद्वा चाक्षुषी दीक्षा इति अविधानं भवति तन्त्रान्तरेषु। शोभनम् अधिगतं दीक्षा कथं भवति इदानीं कस्मैचित् भवता दीक्षा दीयते तदानीम् एवं विधक्रमः अनया रीत्या अपि दीक्षा दातुं शक्यते। अन्यत्र यत् श्री विद्यारणवे अन्यत्र तन्त्रादिषु वरिवस्या रहस्ये दीक्षा विधाने यथा दीक्षा भवति सा च आदेय शिष्यस्य संहारन्यासः अथ स्थूलादिभावेन पठ्यता अथ स्थूलादिभावेन दहेन मंत्रेण तद्धिया पूर्वोक्त कर्मयोगेन शिष्यात्मानं परात्मनि विमज्जयित्वेत्याद्यन्तु क्रमं सर्वं समाचरेत्।
मनसा मनसा शुष्कदग्धोत्थे शिष्यदेहे तथा तथा विन्यसे क्रमयोगेन मन्त्रन्यासं धिया सतः। स्थूलादिभावेन देहमन्त्रेण तद्धिया पूर्वोक्तक्रमयोगेन शिष्यात्मानं परात्मनि निमज्जयित्वा आद्यं तु सर्वं कर्म क्रम समाचरे। शिष्यस्य यथा नेत्रेण वह्निः अर्घ इंदुमयैः नेत्रैः क्रमशः विलोक्य शिष्यस्य स्थूल सूक्ष्म कारणादीन् दग्ध्वा अस्य स्थूल सूक्ष्म कारण इत्यस्य संकोच शरीरम् अपि अविधानं भवति। तत्र अन्यत्र तस्य यम इत्यादि वायव्य धारणया शिष्यस्य संकोच शरीरं शोष्य तदनन्तरं रम इति आग्नेय धारणया तं किं कृत्वा दग्ध्वा तदनन्तरं तस्य अभिषेकः क्रियते। किन्तु अत्र स्थूलादिभावेन देहमन्त्रेण तन्धिया यद्वा तद्धिया यद्वा यद् बुद्धि प्रोक्तं सर्वत्र मतिमान् दीक्षेत आगमेषु मतिमान् दीक्षेत इति तर्हि प्रोक्तं। स्वयं स्वात्मानं विष्णुसङ्कल्परूपं चक्रात्मकं ध्यात्वा स्वनेत्र प्रमात्र प्रमाण प्रमेय स्थूल सूक्ष्म और पर शरीरत्वं शरीराणि शिष्यस्य संदहेत। पूर्वोक्त क्रम योगेन शिष्यात्मनि परात्मनि यथा स्वशरीरे कृतम् आत्मनः स्थूलं सूक्ष्मे सूक्ष्मः परे संयोज्य तदनन्तरं यत् तद्वत् यथा आत्मानं प्रविश्य तदनन्तरं आत्मनि सर्वं संप्रवेश्य इदानीम् एकखण्डैकरसाकारः स्वयम् अवशिष्यते। तदनन्तरं ततः किञ्चित् अवतीर्य तदनन्तरं न्यासादिकं कृत्वा शिष्यस्य शरीरेपि एवमेव भावनीयं। शिष्यात्मानं परात्मनि निमज्जयित्वा शिष्यम् अपि परात्मनि निमज्जयित् तर्हि अत्र दीक्षायाम् अद्वैतप्रयोजनं। यं श्रीचक्रं स्वात्मा भेदेन आचार्येण अभ्युपगन्तव्यं भावनीयं तमेव भावं शिष्यं प्रापयति। तया एव रीत्या शिष्यमपि तमेव भावं प्रापयति। निमज्जयित्वा इत्याद्यं तु क्रमं सर्वं समाचरेत्। तदनन्तरं यत् सर्वं क्रमः पुरा यत् प्रोक्तं तत् समाचरेत्। मनसा शुष्कदग्धोत्थे शिष्यदेहे तथा तथा शिष्यस्य शुष्कदग्ध उत्थ शिष्यदेहे। शुष्कः कथं? शुष्कः वायव्यधारणया शिष्यस्य संकोच शरीरं संशोष्य तस्य शोषणं कृत्वा शिष्यशरीरस्य तदनन्तरं आग्नेयधारणया शिष्यशरीरं दग्ध्वा तदनन्तरं विन्यसेत् क्रमयोगेन मन्त्रन्यासं धिया ततः तदनन्तरं यथा स्वशरीरे कृतं पुनर्न्यासं समाचरेत्। प्रवेश्य चात्मानं पुनर्न्यासं समाचरेत्। तद्वत् शिष्यशरीरेऽपि क्रमयोगेन क्रमशः अंगेन करांगन्यास हृदयादिन्यासः मातृकान्यासः तत्र शिष्यशरीरेऽपि विधाय पुनः तस्य मन्त्रात्मकं दिव्यं शरीरम् उत्पादयेत् इत्येव दीक्षा विधानम्। अतएव इहापि तृतीयं जन्म भवति। प्रथमः भवति मातुः गर्भात्, द्वितीयः भवति सावित्रं जन्म, तृतीयं गायत्र्याः उपदेशेन, तृतीयं भवति विद्यायाः उपदेशेन। विद्यात्मकं तृतीयं शरीरम् उत्पादयेत्। अथ तस्योपदेष्टव्यः सहाङ्गो मन्त्रनायकः। तदनन्तरं शिष्यस्य शोधनादिकं विधाय मन्त्रन्यासादिकं कृत्वा तदनन्तरम् अंगेन सह यत् सुदर्शनस्य भगवतः अंगमन्त्रा अपि सन्ति तत्र उत्तरे वर्तते, उत्तरे भागे वर्तते, द्वितीये भागे। यतो पाठ्यक्रमे 20 अध्यायपरिमितं वर्तते अतएव अस्य बहुविस्तरः नास्ति। साङ्गोपाङ्गः मन्त्रनायकः शिष्यम् उपदिशेत्। सार्धप्रतिपत्तिश्च अर्थम् अपि उपदिशेत्। बहुविधा अर्थः पुरा प्रोक्ता।
सूक्तार्थः प्रोक्तः सकारेण अर्थः सहस्रशीर्घे इत्यादि, हकारेण हिरण्यवर्णां हरिणीम् इत्यादि लक्ष्मी सूक्तम्, एवं सुराकारेण अपि अन्यत्र किमपि प्रोक्तम्। सारथाः स प्रतिपत्तिश्च यो यो भावः पुरोदितः। पुरो नाम अस्मिन् प्रकरणे अस्मिन् हरिभुज्ञसंहितायां पुरा यः यः भावः प्रोक्तः एवं गृहीतमात्रे तु मन्त्रनाथे सनातने उत्पद्यते स्वयं चित्ते प्रत्ययो देव निर्मितः। तदनन्तरं मन्त्रनाथे सनातनं मन्त्रनाथं यदानीं शिष्यः गृह्णाति ग्रहणमात्रेणैव चित्ते देवनिर्मितः प्रत्ययः स्वयम् उत्पद्यते। तत्र अतः परं शिष्येन स्वभावनया यत्नपूर्वकं वा किमपि न करणीयं, तत् स्वयं सहज एव स्वरसतोपि भगवान् विष्णुसङ्कल्परूपः सुदर्शनः स्वयं स्वात्मानम् आविष्करोति। स्पष्टं जातम्? एतावता आचार्येण किं कृतम् इति प्रोक्तम्। आचार्यकृत्यम् इदानीं शिष्यकृत्यं पठ्यतां। सम्यग् वित्तं गृहीतेन सम्यग् न श्रूयते भगवन्। सम्यगित्थं गृहीतेन मन्त्रेणानेन मन्त्रवित् कृतार्थं मन्यमानस्वं गुरवेथे निवेदयेत्। आत्मानमथ चात्मीयं यत् किञ्चिदुत विद्यते विना पापमनिष्टं च सर्वं तस्मै निवेदयेत्। एवं निवेद्यमन्वीत कृतार्थोऽहमिति स्वयम्। एतावता शिष्येण अत्र यस्य शक्तिपातः जायते अतीव उत्तमाधिकारिणः ते विसंज्ञाः भूमौ निपतन्ति। यस्य शक्तिपातः भवति ते तादृशा शिष्या गुरवश्च कलौ दुर्लभाः सन्ति। केषाञ्चित् भवति, न भवति इति न वक्तव्यं। ते उत्तमा पुरुषः। तो तेन यत्किमपि अनात्मजातं तत्सर्वं गुरवै पूर्वमेव समर्थितं, तर्हि एव तु तस्य दिव्यं कायं समुत्पन्नं। दिव्यं कायः, दिव्यः कायः तर्हि एव समुत्पन्नः। मध्यमाः भवन्ति ते निपात्यन्ते। ते कश्चित् गुरुणा, गुरुशक्तिना, रुद्रशक्त्या वा ते गुरुचरणेषु निपात्यन्ते। सम्यग् इत्थं गृहीतेन मन्त्रेण अनेन मन्त्रवित् कृतार्थं मन्यमानः स्वयं कृतार्थः। अहं कृतार्थः कृतिकृत्यः, यत् अन्यत् किमपि मया न करणीयम् इति शिष्यः मन्त्रलाभेन कृतकृत्यः भवति। स्वं गुरवेथ निवेदयेत्। स्वयं स्वात्मानम् और यत्किमपि तस्य वर्तते तत्सर्वं गुरवे निवेदयेत्। आत्मानमथ चात्मीयम् आत्मानं निवेदयेत्, आत्मीयं निवेदयेत्। यदि किमपि तस्य पार्श्वे स्यात् चेत् शिष्यस्य पार्श्वे तु तेन व्यवधानं भविष्यति। यत् किञ्चित् उत विद्यते विना पापमनिष्टं च सर्वं तस्मै निवेदयेत्। पापम् अनिष्टं तत् स्वकीयं पापं न निवेदयेत्, अनिष्टं न निवेदयेत्। श्रवणं? पापं गुरवे न दद्यात्। गुरवः यदानीम् एवं इत्थं भूता कृतकृत्य शिष्यः पाप्मा नैव अवशिष्यन्ते, अनिष्टापि न अवशिष्यन्ते। अतैव ये काक्वा एवं प्रोक्तं। काक्वा वक्तृक्तिः भवति, विदग्धोक्तिः। येन विना पापम् अनिष्टं च ते तु दीक्षामात्रेणैव संदग्धाः। तैव पाप्मापि न समर्प्यन्ते, अनिष्टमपि न समर्प्यन्ते। अन्यत् सर्वम् आत्मानम् और आत्मीयम्। आत्मानम् आत्मसंबन्धं यद् भवति तत्सर्वं गुरवे निवेदयेत्। एवं निवेद्यमन्वीत कृतार्थोऽहम् इति स्वयम्। एवं निवेद्य कृतकृत्यः आत्मानं मत्वा एवं विधो यच्छलेन मन्त्रस्वेन प्रकाशते। यदि एवं अनन्यः शरणापन्नः भूत्वा मन्त्रदीक्षां गृह्णीयात् तर्हि स्वयं मन्त्रः स्वयं स्वात्मानं प्रकाशति। यदि मन्त्रः द्वित्रिधा भवति, ते जननी त्रिधाम घटिता स्थूलाति सूक्ष्मापरा तानां न हि गोचरा कथमपि प्राप्तुं नुताम् आश्रये। स्थूला मूर्तिः भगवतः विग्रह इत्यादिकं शालग्रामशिला यद्वा सुदर्शनचक्रं के कस्मिंश्चित् आगमे मया हेतिराज भगवान् सूर्य एव सुदर्शनचक्रम्।
तो दिवाकर जी सुदर्शन सूर्य भगवतः सूर्यस्य मण्डलस्य परितः रश्मयः सन्ति। जी आ रश्मय एव अहर्गणाः सन्ति इति कस्मिंश्चित् तन्त्रे वर्तते। एकस्मिन् तन्त्रे गोमातुः शरीरे रोमाः रोमा एव अहर्गणाः सन्ति। जी तत्र अहर्गणा इति कृतयुगस्य प्रथमं दिवसम् आरभ्य कलियुगस्य अन्तिमदिवसपर्यन्तं यावन्तः दिनानि भवन्ति जी ताः गोमातुः शरीरे निवसन्ति। जी मतान्तरे सूर्यस्य भगवतः सूर्यस्य एव सुदर्शन चक्रबुद्ध्या केचन केचित् सात्वतागमेषु बुद्धि उपासना की। श्रीकृष्णस्येतत् चित्रं क्षितिभरहरणं कालचक्रायुधस्य। कालचक्रायुधः भगवान् सूर्यः सुदर्शनः वा स एव सुदर्शनः सूर्य एव सुदर्शनः। जी सूर्य एव सुदर्शनः वर्तते किन्तु गोमाता इति रोम अहर्गणाः रोमाः सन्ति। अहर्गणा इदानीम् अहर्गणानां प्रसङ्गः चलति स्म। चलति स्म। एवं निवेद्यमन्वीत कृतार्थो एवं यच्छलेन एवं यो यच्छलेन मन्त्रस्त्वेन प्रकाशते भावस्य तारतम्येन तत्तद् दीक्षादि साधनम्। एवं यदि छलं विना मन्त्रः स्वयं स्वात्मानं प्रकाशयति। कथं प्रकाशयति? यमैवैष विवृणुते तनुं सां तेनैव लभ्यते एष आत्मा। सूक्ष्ममूर्तिः मंत्रात्मिका परामूर्तिः, स्थूलमूर्तिः विग्रह, सूक्ष्ममूर्तिः यंत्रम और कारण परामूर्तिः मंत्रात्मिका। सा परामंत्रात्मिका मूर्तिः कथं लभ्यते? सा परामंत्रात्मिका मूर्तिः स्वयं स्वात्मानम् आविष्करोति। यत्नसाध्यं न भवति। अतएव मंत्रः स्वेन प्रकाशते। यदि छलं विना एवं भावः भवति, गुरुप्रणतिः मंत्र दीक्षा गुरुप्रणतिः क्रियते, तदनन्तरं स्वयं मंत्रः स्वात्मानं प्रकाशते। मंत्रस्य यः अधिदेवता स स्वयं स्वात्मानं प्रकाशते। भावस्य तारतम्येन तत्तद् दीक्षादि साधनं दीक्षया दीक्षयित्वाथ पात्रयित्वा अथवा धिया संस्कारेण अथर्वणेन यद्वा संस्कृत्य मंत्रतः मंत्रोऽयम् उपदेष्टव्यो गुरुणा गुरुसेविनः। अत्र गुरुसेविनः सेविने ये सप्तमी स्थाने षष्ठी न सेविने ये चतुर्थी स्थाने षष्ठी वर्तते। तत्र भावस्य तारतम्येन भगवान् सूर्यः अपि सुदर्शन एव। सूर्यमण्डले यत्किमपि अत्र प्रोक्तं तत्सर्वं सूर्यमण्डले विनिवसति। सूर्यमण्डले वा ये आगतः छलेन, छलं विना कौटिल्यं किमपि तत्र अच्छलेन वर्तते। व्यग्रचित्तो हतो मंत्रः। यदि संदिग्धः स्यात् मंत्रसिद्धिर्भविष्यति, न वा मंत्रः कदाचित् दुष्टदत्तं तु नास्ति। ये यत्तु मंत्राणां दोषाः सन्ति। छन्दः ऋषि छन्दो विहीनस्तु स तु प्रोक्तो भुजङ्गमः। अस्य मंत्रस्य यथा पुरास्य मंत्रस्य त्रिदेवा ऋषयः सन्ति, ब्रह्मादयः ऋषयः, यद्वा विष्णु ऋषिः, अहिर्वण्यः ऋषिः, पुरा प्रोक्तं न वा? छन्दांस्य भी प्रोक्तानि। यदि ऋषि छन्दं विना कस्मैचित् मंत्रदीक्षा दद्यात् स तु प्रोक्ता भुजङ्गमः। यदि कस्मैचित् बालकाय भुजङ्गमं ग्राहयेत तद्वत् महतनिष्ठाय भवति। भावस्य तारतम्येन तत्तद् दीक्षादि साधनं दीक्षया दीक्षयित्वाथ पात्रयित्वा अथवा धिया। दीक्षया दीक्षयित्वा यद्वा पात्रयित्वा इति तत् शिष्यं पात्रीकृत्वा संस्कारेण बुद्ध्या संस्कारेण अथर्वणेन यद्वा संस्कृत्य मंत्रता संस्कृत्य यद्वा संस्कार अथर्ववेदे प्रोक्तेभ्यः यत् शिष्यं संस्कृत्य पात्रीकृत्वा
अथर्ववेदे यद्वत् नैतदचीर्णव्रतोधीते व्रतविधिवद्यस्तु चीर्णः अथर्वणानां मन्त्राणाम् आदौ शिष्ये पात्रता आधीयते। अथर्वणानां व्रतं भवति शिरसि कांस्यपात्रे अग्निम् आवहन्, अग्निं संस्थाप्य अग्नाया हि वीतये इत्यनेन येन मन्त्रेण अथर्ववेदे वर्तते अग्नि माया वीते प्राणो अभिदाति निहोता तस्य ऋषि इत्यनेन यद् अनेन मन्त्रेण सन्नो अपरः सामवेदस्य मन्त्रेण अग्निं शिरसि आवहन् एक षण्मासपर्यन्तं व्रतः चर्यते। तदनन्तरं स पात्रः भवति, तदनन्तरं तस्मै विद्या दीयते। शिरोव्रतविधिवद्यस्तु चीर्णं यद्वा नैतद् अचीर्णव्रतोधीते अध्ययनेऽपि तस्य अधिकारः नास्ति। पात्रीकृत्वा मन्त्रदीक्षां दत्वा अथवा वैकल्पिकेन संस्कारेण अथर्वेण संस्कारेण यद्वा मन्त्रं संस्कृत्य मन्त्रतः मन्त्रेण प्रोक्तेन प्रकारेण संस्कारं विधाय तदनन्तरं मन्त्रदीक्षां कृत्वा अयं मन्त्रः उपदेष्टव्यो गुरुणा कस्मै गुरुसेविनः। यथा गीतायां नैतद् न च शुश्रूषवे वाच्यं, शुश्रूषा इति पाठभेदेन यः सेवां न कुरुते सन् प्रत्ययः न च शुश्रूषवे वाच्यं, यः श्रोतुं न इच्छति तस्मै न वाच्यं, यः शुश्रूषां पूजा ये सेवादिकं न करोति तस्मै न वाच्यं। न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयते इत्यादिवत् मंत्रोऽयम् उपदेष्टव्यो गुरुणा गुरुसेविनः इत्थं ग्रहणसिद्धेन साधनेनाथवा ज्ञातः। तो केचन मंत्राः ग्रहणसमकालिका एव सिद्धा भवन्ति, ते सन्ति ग्रहणसिद्धा। साधनेनाथवा ज्ञातः वाचां नियमादिपूर्वकं वाङ्निरोधादिपूर्वकं और मंत्रस्य अभ्यासेन जपादिभिः साधनेन यदि सिद्धं मंत्रेण अनेन सिद्धेन कुर्यात् लोकहितं सुधी। तत् यदि सिद्धं भवति कः मंत्रः सुदर्शनमन्त्रः, तेन किं कुर्यात् सुदर्शनमन्त्रेण लोकहितं कुर्यात्। आत्मनः कृते यथा नेत्रतन्त्रे भगवत्यै पृच्छति स्म, भगवत्यै भगवान् मृत्युजित् भट्टारकः कथयति यतो हि भवत्याः लोकानाम् उपकाराय एव पृष्टं तर्हि एव अहं वदामि। एवमेव ये लोकानुग्रहाय लोकानुजिघृक्षया मन्त्रं गृह्णन्ति तेषां कृते कुर्यात् लोकहितं सुधीः। ग्रहणसमकालिकं यदि सिद्धं तत्र केचित् सुमन्त्रेषु मित्र अरि उदासीन इत्यादि दोषाः नानुसन्धीयन्ते। गुरुसन्निधौ तीर्थादौ गृहीतं मन्त्राणां तत्र कूर्मादिचक्रनिर्माणं न भवति। केवलं गुरुसिद्धिदा गुरुवागेव सर्वे ग्रन्था विडम्बकाः। गुरुमुखात् यत् आगच्छति तदैव श्रेयसे। तद्भवति ग्रहणसिद्धाः। यदानीं मन्त्रदीक्षा गृह्यते तदानीं सिद्धा भवति। अन्येषां साधनेन, अन्येषां पुरश्चरणादिकं जपो होमः तर्पण ब्राह्मण भोजन दीपदान इत्यादि षडंग उपासनया पुरश्चरणेन मंत्राक्षर लक्ष्य संख्या जपेन साधनेन सिद्ध्यन्ति मंत्राः। तादृशेन सिद्धेन मंत्रेण किं कुर्यात् लोकहितं कुर्यात्। क्षुद्रार्थं मंत्रो न प्रयुज्यः न जातु यस्य कस्यापि क्षुद्रस्यात्मन एव वा लौकिके अर्थे विधिः कार्या क्षुद्रकृत्यं हि तत्स्मृतम्। लौकिके अर्थे गोभू हिरण्य इत्यादि लोभेन मंत्रस्य विनियोगः न क्रियते। केवलं भगवत्प्रसादाय यद्वा लोकोपकाराय वा दीक्षानन्तरं लोकोपकाराय मन्त्रः विनियोज्यः न तु क्षुद्रस्य आत्मनः परस्य वा क्षुद्रकृत्यार्थं मन्त्रः न नियोज्यः। अविचारादौ तत्र प्रोक्तं मातंगी क्रमे
सप्तजन्मनि चाण्डालः मृतश्वः चाभिजायते। ओ, यह एतेषां मंत्राणां मारणमोहन उच्चाटन वशीकरण विद्वेषणादौ विनियोजयेत् ईदृशान् मंत्रान् स शतजन्मनि चाण्डालः एक शतजन्मपर्यन्तं चाण्डालः भवति। पश्चात् मृतः श्वा चाभिजायते। मृतः स श्वानयोनिम् आपद्यते। यतोहि येषु द्वेषप्रवृत्ति रागप्रवृत्तिं विना क्षुद्रकर्मसु कस्यचित् प्रवृत्तिर्न भविष्यति रागद्वेषं विना। तो रागेण भी तत् किं प्रोक्तं नमां किं प्रोक्तं गीतायां किं प्रोक्तं ततो माम प्राप्यैव कौन्तेय ततो यान्त्यधमान् तानहं दिशतः क्रूरान् संसारेषु नराधमान् क्षिपामि यजस्रमशुमान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढाः जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। अतएव रागद्वेष प्रेरितेन प्रेरणया मंत्रः न करणीयः। आत्मरक्षार्थं पुरा प्रोक्तम् रक्षा विधाने रक्षोघ्न मंत्रत्वेन अपि अस्य भवति। गीतायां मधुसूदन सरस्वती महाभागेन लिखितं गीतायाम् अस्य टीकायाः नाम किम् अस्ति गूढार्थ दीपिकायां रक्षोघ्नः मंत्रः एतत् रक्षोघ्नः मंत्रः वर्तते। रक्षोघ्नः मंत्रः अष्टाक्षरं सुदर्शन मंत्रम् अनुद्य स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्ररिष्यति अनुरुज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः पुनः सौदर्शनं मनुम् उक्त्वा नारायणाष्टाक्षरं पठित्वा हुं फट् इति यद्वा नारायणाष्टाक्षरं पठित्वा सुदर्शन मंत्रं पठित्वा हुं फट् इति सुदर्शन मंत्रे समायाति। सुदर्शन मंत्रम् अष्टाक्षरं दशाक्षरं हुं फटन्तं वर्तते। अनेन सर्वेपि ये ग्रहबाधा नक्षत्रबाधा सर्वं नश्यति। अतीव सुदर्शन मंत्र प्रसिद्धः वर्तते। हाँ लौकिके अर्थे सुदर्शन अस्माकं श्रीविद्याक्रमेपि कस्मिंश्चित् आम्नाये सुदर्शन मंत्रः अस्ति। लौकिके अर्थे विधिकार्यः क्षुद्रकृत्यम् इति तत्स्मृतम्। यदि लौकिके क्षुद्रप्रयोजनाय क्रियते अनेन कश्चित् रक्षा भवति आत्मनः अपि रक्षा भवति। कस्यचित् बालस्य ग्रहाविभूतस्य यद्वा विषण्णस्य रक्षा जायते तेन किं भवति तेन तस्य परोपकारः भवति। किन्तु कस्यचित् उत्सादनाय कस्यचित् अनिष्टाय मंत्र प्रयोगः न कर्तव्यम् इति वक्ष्यति भगवान् इति वदति अहिरबुद्ध्यस् इति भगवान् अहिरबुद्ध्यः। मंत्रप्रयोगविषयाः पठ्यताम्। त्रैलोक्यस्य रक्षायै कृष्णन जी सन्ति क्यों? त्रैलोक्यस्य रक्षायै भुवश्चक्रस्य वा कृते राष्ट्रस्य वाथ राज्ञो वा राजमात्रस्य वा कृते भावायैव विधिकार्यो नैवाभावाय कर्हिचित्। त्रैलोक्यस्याथ रक्षायै इदानीं राजबाधा भवति यथा इदानीं किं भवति करोना बाधा वर्तते। करोना बाधा वर्तते तो प्रसिद्धम् इदानीं कति वर्षाणि व्यतीतानि वर्षद्वयं त्रैलोक्यस्य रक्षार्थं त्रैलोक्ये कश्चित् उपद्रवः यथा सप्तशत्या सर्वेपि मन्त्रेषु अपि एवमेव ऊहनीयम्। त्रैलोक्य तस्य रक्षार्थं किं भवति पापानि सर्वजगतां प्रशमं प्रयासु उत्पातपाकजनिताश्च महोपसर्गः प्रणतानां प्रसीदत्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव। तद्वद्यापि भगवतः विष्णोः संकल्परूपस्य सुदर्शनस्य भगवतः आराधना जपादिकं किमर्थं करणीयं त्रैलोक्यस्य हितार्थं रक्षार्थं। भूचक्र केवलं भूलोकस्य वा
सर्वादौ तु त्रैलोक्ये त्रैलोक्य समस्ता सुखिनो भवन्तु सुखिनो भवन्तु त्रैलोक्य त्रैलोक्य नोचेत् भुवश्चक्रस्य वा कृते काले वर्षतु पर्जन्यः पृथिवीशस्य शालिनी भूलोकस्य मंगलाय क्रियते भूलोके भूमण्डले न कश्चित् दुःखभाग् भवेत् भूमण्डले अस्य सुदर्शन मंत्रस्य जपफलम् यदि अनेन अपि न चेत् यदि तत्रापि अधिकारः नास्ति भूमण्डलस्य सार्वभौमरक्षार्थं कस्यापि अधिकारः नास्ति तत्र राज्ञाम् अधीनं भवति चक्रवर्तिनः राज्ञाम् अधीनत्वेन एव तत्र भूमण्डलस्य मङ्गलाय यत्किमपि राष्ट्रस्य वा केवलं स्वराष्ट्रस्य भारतवर्षे राष्ट्रेऽस्मिन् किं राष्ट्रे किमर्थे एकं मङ्गलसूत्रं वर्तते आब्रह्मन् ब्रह्मणो वर्चसि ब्राह्मणो ब्रह्मवर्चसि जायेता मा राष्ट्रे राष्ट्रस्य वा अथ राज्ञो वा राजरक्षा पुरा अस्माभिः अधीतं राज्ञां रक्षितेन देशे अराजकता न भविष्यति तथैव राज्ञां रक्षितेन राज्यं रक्षितं स्यात् राजमात्रस्य वा कृते भावाय विधिकार्यः भावाय नाम भावाय एव विधिकार्यः नैव अभावाय करिचित् भावाय पुष्टिकर्मणि यतो हि भगवत्याः पुराय महालक्ष्मी इति पदेन पंचीकृत्य कारित्वं यद् भगवत्या महालक्ष्म्या प्रोक्तं तद् भावाय भवति सैवाभावे तथा अलक्ष्मी विनाशायोपजायते भवकाले नृणां सैव भोगस्वर्गापवर्गता भोगं प्रयच्छति स्वर्गं प्रयच्छति अपवर्गं मोक्षम् प्रयच्छति अतएव भावाय एव विधिकार्यो नैव अभावाय करिचित् अभावाय कदानीमपि ये मंत्रादि विनियोगः साधनं न करणीयम् तो यदि मंत्रः ग्रहणसिद्धः नास्ति ग्रहणसिद्धेन नाम ग्रहणसमकालिकम् एव मन्त्रः सिद्धं यदि तादृशं नास्ति साधनम् अपेक्षते तदनन्तरं तत्कृते किं करणीयं पुरश्चरणार्थं कश्चित् देशः अनुसन्धेयः देशस्य परिग्रहः क्रियते पर्वताग्रे नदी तीरे विष्णोरायतने ऋषीणामाश्रये वापि आश्रमे वापि सिद्धानाम् आलये वा भवामायतने वापि वन्यायतन एव वा पुरश्चरणार्थं प्रदेशः क्व गृह्णीयात् तत्र भूमिपरिग्रहः क्रियते अस्य कस्मिन् पञ्चरात्रागमे अस्य बहु विस्तारः वर्तते तत्र भूमिं संशोध्य पर्वताग्रे पर्वतस्य शिखरे नद्याः तीरे नदी नाम निम्न महानदी ये समुद्रापगायाः नद्याः तीरे नदी इति नामग्रहणे नामग्रहणे किं भवति नदी तीरे नाम महानद्याः तीरे गंगादिनदीनां तीरे समुद्रापगायाः तीरे विष्णोरायतनेऽपि वा विष्णुआयतने विष्णोः देवालयादौ ऋषीणाम् आश्रमे वापि यत्र ऋषीणाम् आश्रमाः सन्ति कण्वादि ऋषीणां यद्वा इदानीं ये ऋषिकल्पा महात्मानः सन्ति तेषाम् आश्रमे सिद्धानामालयेऽपि वा सिद्धानां स्थाने सिद्धस्थानादि गवाम् आयतने वापि गोशालायतन एव च यत्र यज्ञागारे यज्ञमण्डपे प्रकरणं प्रशस्यते वन्यायतन एव च त्रिविकृच्छ्रे विशोध्यत्वं गायत्री नियुतेन वा त्रिभिर्वा ब्रह्मकूर्चोत्थैः स्नातैः शाश्वतचोदितैः यदि मंत्रः दीक्षा ग्रहणसिद्धः नास्ति ग्रहणसमकालिकम् एव सिद्धमन्त्रं नास्ति तत्र अरिमित्रादि दोषान् अपसार्य ये केचन तत्र संजीवन आप्लावन तर्पणादिभिः प्राणनादिभिः मन्त्रं संशोध्य संस्कृत्य तदनन्तरम् आत्मना त्रिभिर्कृच्छ्रैः विशोध्य
शरीरशोधनं त्रिभिः कृच्छ्रैः तत्र त्रिभिः कृच्छ्रैः पञ्चचत्वारिंशत् दिनपर्यन्तं कृच्छत्रयं पञ्चचत्वारिंशत् दिनपर्यन्तं भवति नव पञ्चचत्वारिंशत् दिनपर्यन्तं पञ्चदशदिनं यावत् एकस्मिन् दिने एकग्रासः द्वितीये ग्रासद्वयं तृतीये चतुर्थः पञ्चमे दिने 15 ग्रासाः तदनन्तरं न्यूनं कृत्वा तदनन्तरं वृद्धिं कृत्वा 45 दिवसैः स्वशरीरं विशोध्य वैकल्पिकेन गायत्री नियुतेन नियुतं कति भवति 10,000 1,00,000 दशलक्षम् अयुतनियुतं तो वैकल्पिक कृच्छत्रयं वा कुर्यात् लक्षत्रयं वा कुर्यात् लक्षत्रय गायत्र्याः नहीं लक्षत्रयेन गायत्री नियुतेन 10,00,000 गायत्री मंत्रं वा जपेत् अत्र गायत्री इति सुदर्शन गायत्र्या अभिप्रेतं यद्वा ये अस्माभिः गायत्री इत्यनेन अस्य हिन्द्यां किं लिखितं गायत्री इत्यनेन इत्यस्य अर्थः किं कृतं गायत्री जप से गायत्री मात्रं लिखितं गायत्री मन्ये ये गायत्री सावित्री यत् तत्सवितुर्वरेण्यम् इत्यादि 10,00,000 गायत्र्या जपेन शरीरं शोधयेत् 10,00,000 इति अक्षरलक्षम् इति न अक्षरलक्षं तु 24 बहु भवति त्रिभिर्वा ब्रह्मकृत्यैः सहस्रापुट दशलक्षं भवति न नैवं सहस्रार्थ इति तु मन्त्रस्य पुरश्चरणे सर्वादौ दीक्षां महासङ्कल्पादिकं विधाय तदनन्तरं कृच्छत्रयं कृत्वा तस्य पुरश्चरणे अधिकारसिद्ध्यर्थं पञ्च अस्य कृच्छ्र 45 दिनपर्यन्तं कृच्छ्रचान्द्रायणं वा कुर्यात् 10,00,000 गायत्र्याः जपं वा कुर्यात् 10,00,000 गायत्र्या जपे भवति मासपर्यन्तं वा लगति त्रिभिर्वा ब्रह्मकूर्चोत्थैः ब्रह्मकूर्चे त्रिभिः स्नानैः सात्वतचोदितैः सात्वतसंहितायां यत् ब्रह्मकूर्च भवति कुशा इत्यस्य निर्मीयते ब्रह्मकूर्चः तो अत्र त्रिभिः नाम त्रिशवणम् इत्यस्य अभिप्रायः भविष्यति नो चेत् ब्रह्मकूर्चोऽथ कुशोदकेन यत् स्नानं भवति तत् केवलं त्रिवारं स्नात्वा एव 45 दिनपर्यन्तस्य व्रतस्य यद्वा नियुतगायत्र्या जपस्य फलं तु विसङ्गतं प्रतीयते हिन्द्याम् अस्य अनुवादः क्रियते पठ्यते 3 ब्रह्मकूर्च से उत्पन्न 3 ब्रह्मकूर्च त्रिभिर्वा ब्रह्मकूर्चोऽर्थै ब्रह्मकूर्च तु कश्चित् ये भवति कुशेभ्यः निर्मीयते तैः स्नानैः तु त्रिभिः नाम त्रिशवणं कृत्वा सात्वतचोदितैः सात्वतग्रन्थेषु यत् प्रशस्तम् एवं कृत्वा अहरेकं हरेर्बिम्बम् आपादम् अवलोकयेत् एकदिनपर्यन्तं हरेर्बिम्बं भगवतः श्रीविष्णोः शरीरम् आनखम् आशिखनखम् अवलोकयेत् ततो भैक्ष्य हविष्यासि यावकेनोत वर्तयेत् ये रविमण्डले अस्य अन्यत्र क्वचित् एवं विधानं वर्तते सूर्यमण्डले हरिं ध्यात्वा हरिबिम्बम् आपादम् अवलोकयेत् यद्वा आपीठम् अवलोकयेत् ये पीठ भवति पीठः तत्र पादन्यासस्थानं ततो भैक्ष्य हविष्यासि तदनन्तरं भिक्षा हविष्यान्नं भुक्त्वा यावकेन उत वर्तयेत् यावकेन यावकः किं भवति यवागु यव तेन केवलं यवमात्रम् अश्नीयात् भैक्ष्यं नाम विहितं यतीनां ब्रह्मचारिणां यत् विहितं भिक्षाटनं तेन यत् प्राप्यते भिक्षामृतं तं वा अश्नीयात् हविष्यान्नं वा अश्नीयात् केवलं अवगं वा अश्नीयात् पयोवृतः दुग्धमात्रं वा पिबेत् हविष्यासि
यत्र किं भवति यज्ञशिष्टं विघसमात्रम् अश्नीयात् यथा वा शकुनियात् नरः। अत्र वैकल्पिकेन सर्वादौ इदानीं कलिः वर्तते, सर्वसाधन बाधकः कलिः वर्तते, तो यथा संभवति इत्यपि विकल्प। अशक्तौ यथा शक्यते यथाशक्तिः। किं कुर्यात् जपेत् लक्षाणि षण्मन्त्री षट्लक्ष परिमितं जपं कुर्यात्। जुहुयात् चायुधानि षट्लक्ष मंत्रम जप्त्वा और एक षट सहस्र तद्दशांशं षष्टिसहस्रं होमः सहस्रं तर्पणं तद्दशांश होमः तद्दशांश तर्पणं मार्जनम् अध्ययति षट्शत ब्राह्मणान् तर्पयेत् भोजयेत्। यद्वा ब्राह्मण भोजनात् पूर्वं किं भवति जपः होमः जमो होमस्तर्पणं च मार्जनम् इति अत्र अवचनेनैव उवाच। षट्सहस्रं षष्टिसहस्रं होमः, 600 तर्पणम् और 600 मार्जनम्। सहस्रारहं भट् मार्जयामि, सहस्रारहं भट् मार्जयामि, ओम सहस्रारहं भट् मार्जयामि। तदनन्तरं 60 ब्राह्मणान् भोजयेत्। तो एवं ब्राह्मण भोजनमपि किञ्चित् न्यूनं भवति। ब्राह्मणमपि तस्मिन् अन्तराले तर्पयेत् इत्यस्य अग्रे मार्जनम् अपि यदि प्रविश्यते, यदि मार्जनम् अपि क्रियते तर्हि 6 संख्या ब्राह्मणाः भोज्यन्ते। अस्मिन् कलौ 6 संख्या का ब्राह्मणाः अपि आनीतुमपि न शक्यते। ब्राह्मणा दक्षिणापि तद्दशांश दक्षिणा। 6 संख्या एकैकस्मिन् 100 रूप्यकाणि दत्ते सति कति भवन्ति? 60000 तु दक्षिणा एव भविष्यति। मन्त्रसिद्धिः एवं जपः होमः तर्पणं च मार्जनं विप्रभोजनं षडांग पुरस्चरणं भवति। एवं विधाय अच्छलेनेति वृत्तस्य मन्त्रणाथ प्रसीदति। अच्छलेन अनार्जवं विहाय, अनार्जवं विना स्थलं विहाय सरलेन चित्तेन मन्त्रनाथः प्रसीदति। प्रसन्ने मन्त्रनाथे किं भविष्यति? प्रसन्नेनान मन्त्रेण रक्षा लोकानुकम्पया। तदनन्तरं तस्यापि सहस्रारवत् किं भवति? लोकानुग्रह सामर्थ्यं जायते, शक्तिः जायते। रक्षा लोकानुकम्पया राजार्थितेन वै कार्य। वै नामत्र निश्चयेन, स्वयं तद्वत् न करणीयम्। ये किं भवति, केचन ये येषां कश्चित् नाम भवति, स्वयं ये स्वमनः कल्पितम् एव जनान् अनुग्रहीतुम् उद्यता भवन्ति, तेषां राजबाधः भवति। यदि राजकल्पः कश्चित् प्रभुकल्पः वा पुरुषः तं प्रार्थयेत्, भवान् अतीव तापसः, भवता अनुष्ठितेन मन्त्रेण लोकानाम् उपकारः स्यात् इति राजार्थितेन वै कार्य। वै अत्र वैकल्पिकं नास्ति, किन्तु अवश्यम् आर्धकारपण्यतः क्वचित् आर्धकारपण्यतः यद्वा अहं जनानाम् इदानीं जनाः केचन रुद्राः तापसाः किं कुर्वन्ति? विश्वकल्याणार्थं कोटिमुख होमः, अर्बुदमुख होमः, न्यर्बुदमुख होमः इत्य आरभन्ति। तदनन्तरं सामग्री गृहे गृहे गत्वा क्वचित् घृतं याच्यते, क्वचित् हविष्यं याच्यते। तो अर्थकार्पण्यात् किमपि न दर्शितः सम्यक्। मन्त्रनाथस्य विस्तरः। मन्त्रनाथः अत्र विशेषरीत्या सुदर्शन मन्त्रनाथः मुख्यतया सर्वे प्रायशः वैष्णवमन्त्राणाम् इति ते दर्शितः सम्यक् मन्त्रनाथस्य विस्तरः।
मंत्रे अनधिकारिणः, मंत्र अनधिकारिणः। पठ्यताम् अग्रे। ये बहु महत्वपूर्णं वर्तते। अन्तिमः श्लोकः, अन्तिमः श्लोकार्धः। नादान्तः विगतेऽध्याये, यत्र मंत्राक्षराणां वैष्णवरीत्या और ये कुंडलिनी योगस्य वर्णनम् आसीत् मूलाधारात् उपरि तदनन्तरं नादः भवति। आदौ मातृकाक्षराणि भवन्ति, तदनन्तरं भवति नादः अर्धेन्दुः, पश्चात् बिन्दुः, तदनन्तरं नादः, तदनन्तरं भवति नादान्तः। नादान्तः श्रीक्रमे नादान्तः बहिश्चक्रं भवति, बहिर्दशारः। नादान्तैः श्रावणीयोऽयम्। नादान्तैः ये नादानुसन्धानं कुर्वन्ति, दीर्घघण्टानिनादवत् यस्य नादश्रवणे यस्य पाठवं तैः श्रावणीयोऽयम्, अर्थात् मंत्रदीक्षा करणीयं। नैव यादृश तादृशैः। नादान्तैः सप्तमे नादे नादं नादित शास्त्रबद्धधरणं शास्त्रैकवेद्यं शास्त्रावादिकपाल शास्त्रं शास्त्रं साधनदिव्यरूपमलं प्रोत्साहन उत्पन्नं शब्दब्रह्म सुदृढं। तत्र नादे सप्तमे नादे तत्र जीवभेदः नावशिष्यते, जीवभेदो न वास्तवः। जीवयोर्भेदः नावशिष्यते, जीवीश्वरयोर्भेदः नावशिष्यते। रूपेण भोगी च भिक्षुरूपेण भिक्षुकः इत्याह जीवभेदो न वास्तवः। जीवभेदः नावशिष्यते और जीवीश्वरयोर्भेदः तत्र नावशिष्यते। तर्हि तस्मिन् नादान्त पर्यन्तं ये नादानुसन्धाने दक्षाः सिद्धाः सन्ति, तेभ्यः श्रावणीयः, तेभ्यः श्रोतव्यम्। अत्र अस्माकं वैवस्यारहस्ये तु गुरुवक्त्रं भवति समनी, उन्मनी भवति गुरुवक्त्रं, समनी भवति शिष्यकरणम्। अर्थात् शिष्यकरणयोः वक्त्रात् करणात् करणोपदेशेन सम्प्राप्तं ममनी। अत्र वैष्णवागमे नादान्तैः श्रावणीयोऽयम् और नादान्ते श्रवणीयोऽयम्। अत्र उभयत्रस्य संगति। अस्य हिंदी पठ्यताम्। मंत्र के अनधिकारी इसे अदांत अजितेंद्रिय न श्रूयते महाभाग, कृष्णन महाभाग। ध्वनि नहीं आया। मंत्र के अनधिकारी इसे अदांत अजितेंद्रिय को कभी न देना चाहिए, अथवा जैसे तैसे कहीं भी किसी को नहीं देना चाहिए। अच्छा, न अदांत श्रावणीयोऽयम्, तत्र अस्य अर्थः न अदान्तैः। अदान्तैः तत्र नया इति द्वितीये तस्य निरोधः जायते। दान्तैः श्रावणीयोऽयम्। मन्ये नादान्तैः नादान्तपर्यन्तं येषां गतिः तेभ्यः श्रवणीयम्। अर्थान्तरूहे नैव यादृश तादृशे यस्मै कस्मैचित् न दातव्यम्। अदान्तैः न श्रावणीयोऽयं यावत् शमदमादिभिः उपकृतः न भवति तावत् अयं पुत्रः कस्मैचित् न प्रदेयः इत्यपि यथा अनुवादरीत्या इत्यपि समीचीनम्। नादान्तैः इति न अदान्तैः इति समीचीनं भवति। दान्तैः नादान्तैः एकस्तु नयः न वर्तते, द्वितीयः अकारः। न अदान्तैः श्रावणीयोऽयम् अर्थात् दान्तैः श्रावणीयोऽयम्। नादान्तैः ये नादपर्यन्तं येषां श्रवणं जातम्। अदांत अजितेंद्रिय अदान्तः इत्यपि अस्य प्रथमे अष्टमे काण्डे एकस्मिन् काण्डे तत्र आसीत्
मम मते तु एवं भविष्यति। मम मते नादान्ते नादस्य अन्तः तत्र स्थितैः न दातव्यं। नादान्तैः नादस्य अन्तैः तत्र शक्तिः या प्रोक्तम् अत्र संकल्पो ये अस्य संगति सम्यक् न लगति। श्रावणीयः अत्र तृतीया वर्तते नादान्तैः, श्रावणीयः नादान्तैः, श्रावणी परस्मैपदे वर्तते। नैव यादृश तादृशै यादृशै तादृशैः अर्थात् यस्मिन् कस्मिन्नपि तेषां कृते न दातव्यम्। अर्थान्तरोहे इति ते दर्शितः सम्यक् मन्त्रनाथस्य विस्तरः। पुरायत मन्त्रनाथस्य विस्तरः ये वागात्मकः परा मध्यमा पश्यन्ति वैखरी इत्यादिकं यत् प्रोक्तं तत्र नादस्य अन्ते भवति पश्यन्ति वाक्। पश्यन्ति वाक्। नादान्तैः ये तत्र निष्ठिताः ते नादान्ताः। तैः नादान्तैः तैरेव श्रावणीयः अर्थात् ये नादानुसन्धाने निरताः सन्ति तेषामेव मन्त्रवीर्यं प्ररोहति जागर्ति। अत्र नादबिन्दु परिषदि अपि न ब्रह्मोपासनयादेव ब्रह्मोपासनयादेव ब्रह्मा विष्णु महेश्वराः भवन्ति उपासितानूनं यस्मादेते तदात्मकाः इति वर्तते। न अदान्तैः न श्रावणीयः अजितेन्द्रियः इति नहीं, अत्र अदान्तैः अत्र विभक्तिः का वर्तते। नादान्ताय श्रावणीयोऽयम् इति स्यात् चेत् तर्हि तु अनुवादकमहाभागस्य अर्थः सम्यक् लगति। अत्र तृतीया वर्तते, तृतीया बहुवचनं। नादान्तैः श्रावणीयोऽयं नादान्तैः नादान्तों के द्वारा ही श्रावण न अदान्ताय न अदान्तैः बहुवी न अदान्तेन श्रावणीयो सुसंगतम्। किन्तु मम एवम् अर्थः स्फुरति कि नादान्ते नादः भवति नादः नादान्तः तदनन्तरं भवति शक्तिः। मन्त्रवीर्यं तत्र मन्त्रमहेश्वराणां स्थितिर्भवति। मन्त्रस्य स्थितिर्भवति नादे नादान्ते शक्ति इत्यस्मिन् भवति मन्त्रमहेश्वरः। वरिवस्यारहस्य रीत्या नित्याषोडशकारणवे अत्र सर्वेषामेव मन्त्राणां साफल्यं भवति। क्व नादान्त और शक्ति दशायां नादानुसन्धान निरताः श्रावणीयं यादृश तादृशैः साधारणैव हालिक नापितेभ्यः मन्त्रदीक्षा न दातव्या। श्रवणम्। हाँ स्वामीजी। इति श्री पांचरात्रे तंत्र रहस्ये हरिवज्ञ संहितायां मंत्रग्रहणादि दीक्षा विधानं नाम 10विंशोऽध्यायः। तो एतावता अस्माभिः श्रीचरणः मालिनी तंत्रं श्री मालिनी विजयोत्तर तंत्रं नाम मालिनी वार्तिकं मालिनी विजयोत्तर तंत्रं मालिनी विजयोत्तर तंत्रम् एव मालिनी विजयोत्तरं प्राप्तं। मालिनी विजयोत्तर मालिनी विजयोत्तर एव पाठ्यक्रमे मालिनी विजयोत्तर एव पाठ्यक्रमे वर्तते। आदौ एनं करिष्यामि नेत्रनाथम्। ओम धवलनलिनराजतचन्द्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवपुषम् इन्दुक्षीरवर्णं त्रिनेत्रं मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रवघ्न्यर्गनेत्रं स्वकरगलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि।
द्वारेशानवरन्द्रगा हृदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकम् स्वाधारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावलिः लोकेशकरणानि यस्य महिमा तं नेत्रनाथं स्तुमः। अस्माभिः कियत्पर्यन्तम् अधीतमासीत्? चतुर्दशोऽधिकारः 13 पर्यन्तं। तत्र नानाविधानां देवतानां ध्यानं यथा पातञ्जलेषु प्रसिद्धं यथाभिमतध्यानात् वा इति वा इति ततः प्रत्यक्षचेतनादिगमः प्रत्यक्षचेतनादिगम अन्तरायाणाम् अभावश्च इति प्रोक्तं। तस्य वैकल्पिकेन किं तस्य वाचकः प्रणवः तज्जपस्तदभावनं ततः प्रत्यक्षचेतनादिगमः प्रणव जपस्य विकल्पाः सन्ति यथाभिमतध्यानात् वा। तद्वदिहापि यथाभिमतध्यानम् इत्यस्य केनचित् सिद्धेन योगिना यद् गुरु क्रमात् यादृशं ध्यानं प्राप्यते तादृशेन ध्यानेन तो तादृशेन ध्यानेन सर्वेषां कस्य ध्यानम् आगतः स्कन्धस्य ध्यानं वा कुर्यात्, देव्या वा ध्यानं कुर्यात्, भैरवस्य ध्यानं वा कुर्यात्, विष्णोर्ध्यानं चतुर्भुजस्य विष्णोर्ध्यानं वा कुर्यात्, तस्य क्रमेण वराहस्य ध्यानं वा कुर्यात् और बुद्धस्य ध्यानं वा कुर्यात्। आसीत् ये कस्मिन् उद्योते? त्रयोदशोऽधिकारे। त्रयोदश उद्योतस्य श्लोकः श्लोकसंख्या 34। पठ्यतां तावत्। बुद्ध पद्मासनगतः इति लम्बकर्णः इति चीवराङ्गः इति श्रीचरणः उपदेशितः। श्रीचरणः तत्र सम्यक् उपदेशितं। बुद्धसमासानगतः प्रणम्बश्रुतवीरः इत्यादि। अद्य तु चतुर्दशोऽधिकारः। चतुर्दशः अधिकारः प्रारभ्यते। प्रथमश्लोके निजोजसोजृभ्य निजोजसेव यन्मन्त्रचक्रं स्फुरयन् निजात्म अनुग्रहायाधिकरोति नेत्रं नुमस्तदैशं द्वयदिक् प्रशान्त्यै। नमस्तदेशं द्वयदृक् प्रशान्त्यै इति प्रारम्भ। चतुर्दशोऽधिकार प्रथमश्लोकः तो ध्यानश्लोकः वर्तते चतुर्दशोऽधिकारस्य। बुद्ध इति त्रयोदशाधिकारे 34 श्लोके वर्तते। चतुर्दशे अद्य किम् अध्येयम्? अद्य चतुर्दशोऽध्यायस्य प्रारम्भः। चतुर्दशोऽधिकारः निश्चित्रं साधकेन्द्रस्य राशोराशिपर्यन्तं। चतुर्दशोऽधिकारः यदिदेव परत्वेन वर्णितो मंत्र उत्तमः।
पठ्यतां श्लोकः पठ्यते भगवता निजो जसो भवान् ध्येयो वर्तते दिवाकरजी दिवाकर महाभाग जी स्वामी चरण अस्मि। ये नेत्रतन्त्रं वर्तते भवतां पार्श्वे हाँ वर्तते वर्तते। किञ्चित् पाठ्यतां श्राव्यतां पठित्वा श्राव्यतां चतुर्दशोऽधिकारः निजौजसैवः यन्मन्त्रचक्रं स्फुरयन्निजात्मः अनुग्रहायाधिकरोति नेत्रं नुमस्तदैशं द्वयदृक्प्रशान्त्यै। श्रीदेव्युवाच यदि देवपरत्वेन वर्णितो मन्त्र उत्तमः सर्वेषामेव तन्त्राणां देवतानां च सर्वतः हृदयं परमं येषः मन्त्रराट् सर्वसिद्धिदः किमन्यैर्मन्त्रमुख्यैश्च जप्तैरिष्टैर्वदस्व मे। किमित्यस्यादौ तर्हि शब्दो अद्याहार्यः चकारश्चित्रैः तदा राधनप्रकारैरपि किमिति समुच्चिनोति स्वेति पदं भिन्नम्। एवं पृष्टः श्रीभगवानुवाच साधु साधु महेशानि पृष्टोऽहं यत्त्वया नघे तदहं सम्प्रवक्ष्यामि यत्सारं परमं ध्रुवम्। यद्वस्तु त्वया अहं पृष्टः तत् सम्यक् वक्ष्यामि। यस्मात् एतद् ध्रुवं निश्चितं सत् परं रहस्यं तद् वक्तुम् उपक्रमते। आसीदीदं शक्तिरूपमनौपम्यमनामयं शिवं सर्वगतं शुद्धम् अप्रतर्क्यमतीन्द्रियम्। इदम् इति देहादि प्रमात्रपेक्षयेदन्ताभास्यं यत्किञ्चित् तद्देहाद्यनाविष्ट परिचित प्रमात्रपेक्षया शक्तिरूपं परप्रमात्र भिन्नम्। अतश्च स्वात्मेव स्वात्मना पूर्णा भावा भान्त्यमितस्य तु इति स्थित्यानौपम्यादिरूपं शिष्टं प्रागेव व्याकृतप्रायम्। अतश्च शिश्रिक्षुः स्वेच्छया देवी ज्ञानशक्त्या क्रियात्मकः प्रथमो येषः देवेशः सर्वज्ञः सर्वगः शिवः सर्वसर्वात्मको देव आदिसृष्टिप्रवर्तकः। यच्छक्तिरूपं विश्वम् आसीत् शक्तेः शक्तिमदैकात्म्यात् स एष प्रथमः प्रधानमाद्यश्च सर्वं सर्वं यस्य स सर्वसर्वः आत्मा स्वरूपं यस्य तादृक् स्वेच्छया तथैव ज्ञानशक्त्येति तद्रूपतामाप्त्या क्रियात्मको गृहीतक्रियाशक्तिभूमिकः सन् अनाश्रित सदा शिवात्या भासिन्यः आदिसृष्टिर्गर्भी कृतानन्तावान्तरसर्गसंहार प्रपञ्चायः प्रवर्तक उल्लासकः
एवम् आदि सृष्टिम् उल्लास्य तद भूमावेव। आदिसृष्टिर्गृहीतनन्तावन्त अवान्तर संसर्गसंहार प्रपञ्चायाः प्रवर्तक उल्लासकः इति शिवं सर्वगतं सूक्ष्मं सर्वगतं शुद्धम् अप्रतर्क्यमति अतन्द्रियं सर्वं सर्वसर्वात्मको देवः आदिसृष्टिप्रवर्तकः। आदिसृष्टिप्रवर्तकत्वं किम्? उल्लासकः। आदिसृष्टेः गृहीत अनन्तावान्तर सर्गसंहार प्रपञ्चाय। तत्र सृष्टिपदे इति पदेन केवलं सृष्टिरेव नास्ति, सृष्टिपरम्परा अत्र वर्तते। जी। गर्भीकृत अनंत अवान्तर सर्ग संहार प्रपंचायाः प्रवर्तकः। आदिसृष्टि प्रवर्तकः तत्र यद्भवति नामैकदेशग्रहणे नामग्रहणम् इत्यादिवत् तत्र आदिसृष्टि इति पदेन आदिसृष्टि स्थिति संहार इत्यादीनां पंचकृत्यानां परंपरा तत्र मंगलाचरणे वर्तते। प्रतिविज्ञाहृदयस्य टीकायां नमः शिवाय सततं पंचकृत्य विधायिनी पंचकृत्य विधानस्य सातत्यम् अत्र अभिप्रेतम् इति नेत्रोद्योतकारः। जी। एवमादिसृष्टिरुल्लासस्य तद्भूमा वैव मनो अनुमन्त्रसृष्टैव शिवेन परमात्मना नाना प्रकारा रचिता पृथक् भेद व्यवस्थया यथा तथैव देवेशी सर्वसर्वात्मकः परः। यत्र पुरा सर्वसर्वात्मकत्वं प्रोक्तं तत् सर्वसर्वात्मकत्वं किम्? एवं आदिसृष्टिसमुल्लासस्य तद्भूमा वैव ततो अनुमन्त्रसृष्टिरेव शिवेन परमात्मना नाना प्रकारा रचिता। आदिसृष्टिर्समुल्लासः इति तद्भूमौ आदिसृष्टिभूमौ मन्त्रसृष्टिरेव परमात्मना शिवेन मन्त्रसृष्टिरेव नाना प्रकारा विरचिता। जी। पृथक भेद व्यवस्थया कथं नाना प्रकारा पृथक पृथक भेद व्यवस्थया मन्त्रसृष्टिः विरचिता। तर्हि एव मन्त्रेश्वराः ये मन्त्रनाथाः सन्ति एतेषां यथा तथैव देवेशः सर्वसर्वात्मकः परः। यथा भेद व्यवस्थया नाना प्रकारा सृष्टिः रचिता तस्य सर्वात्मत्वेन सह भगवान् परमेश्वरः स्थितः। साधारणो मन्त्रनाथः सर्वेषामेव वाचकः। मन्त्रनाथः सर्वेषामेव वाचकः। मन्त्रनाथः मन्त्रमहेश्वरः। यदा यदा हि सर्वेषाम् आत्मभूतो यलेपकः मंत्रकोट्यः असंख्याता व्यक्ता व्यक्ता व्यवस्थिता सर्वास्ता सिद्धिदास्तेन आद्यन्तेन निरोधिता। आदिः हृदये अकारः अन्तेन मकारः मतान्तरे द्वादशान्तः। तत्र आद्यन्तिकोटिनिवारणम् इत्यनेन केषाञ्चित् मते हृदयम् आरभ्य द्वादशान्तरं भवति। अस्मदादीनां मते अकारम् आरभ्य मकारपर्यन्तम् अन्तः मकारः। यतो हि अन्यत्र आगमेषु लिखितम् आदिमान्त्यविहीनास्ते मन्त्रा स्युः शरदर्भवत् शरदब्रवत्। यदि आदिमान्त्यविहीना तर्हि सर्वसर्वात्मकत्वे सति एव मन्त्राणां किं भवति? साफल्यं भवति। अनेन ज्ञायते तस्य भगवतः सर्वसर्वात्म साधारणो मन्त्रनाथः सर्वेषां तथैव देवदेवेश सर्वसर्वात्मकः परः। मन्त्रनाथः सन् सर्वेषां मन्त्राणां सर्वात्मकत्वं कथं सिद्धं? यतो हि सर्वमन्त्रात्मकत्वं तर्ह्येव सिद्धं यतो हि मन्त्रनाथः सर्वेषाम् अर्थात् सर्वेषां वैष्णव वेद वैष्णव गारुड़ सिद्धान्तान्ति मंत्रैर्न लिप्यते नोपरज्यते न भेद व्याप्तिं ग्राह्यते लेपकाभिमतानां तेषां तच्चित् प्रकाश सार मंत्र महावीर्यात्मतां विना वस्तुत्वा भावात्। यदि इति यस्माद् एवं तस्माद् अयम् अलेपकः। अत्र शिवस्य सर्वसर्वात्मकत्वं व्याख्याय अन्विति स्वतंत्र प्रकाशात्म बोध प्राधान्यात्मना आनुरूप्येण भेद व्यवस्था इति अनुग्राह्य वैचित्र्य
अनुग्राह्य अनुग्रहवैचित्र्या भासन आशयेन शिवेन नानामन्त्रसृष्टिर्यथा रचिता। अत्र किमासीत् आदिसृष्टेः उल्लासकः नाम मन्त्राणां प्रणेतृत्वं। सृष्टि इति पदेन मन्त्रसृष्टिरेव अत्र अभिप्रेतम्। तथैव मन्त्रसृष्टेः पराद्वयव्याप्तेः मान्यमांशीः इत्याशयेन सर्वसर्वात्मकः। तो मंत्रसृष्टेः परत्वम् अद्वयत्वं या व्याप्तिः पराद्वय व्याप्तिः तत् तस्य व्यवधानं व्यवहितत्वं तस्मिन् मा भूत् इत्याशयेन प्रोक्तं सर्वसर्वात्मकः। परो विश्वमन्त्रपालनपूर्णकृत् साधारणो महासामान्यरूपः अतएव सत् शब्द इव घटादीनां सर्वेषां वाचकः। यतो हि सत् इत्यनेन यत्किमपि वस्तुजातं वर्तते घटपटादीनां सर्वेषाम् एव वाचकः सत्ता भवति। यत्किमपि सत्तामान् तस्य सत् शब्द एव वाचकः। एवं स्व अभिन्न महात्म्यामर्शनः शिवेन एव परमात्मना रचितो निजमहाशक्त्या उन्मीलितः तदा उन्मिषितः तदा च एवं तदा सर्वेषाम् आत्मभूतः हि इति यस्मादेवं तस्माद् अयम् अलेपकः। अलेपकः नाम कस्मैद वैष्णव गारुड़ सिद्धांतादि मंत्रैः न लिप्यते नोपरच्यते न भेद व्याप्तिं ग्राह्यते। जी लेपकाभिमतानां तेषां तच्चित्त प्रकार तर्हि पुरा प्रोक्तम् अस्य मृत्युजित मंत्रस्य तत्तद्बुद्ध्या विनियोगः कृते सति वेद वैष्णव गारुड़ सिद्धांत इत्यादि बुद्ध्यापि यदि मृत्युजित मंत्रः युज्यते तर्हि तस्य अनुरूपं फलं भवति। तत् अनुरूपं फलं तर्हि एव भवति यतो हि तत्तत् मन्त्रविशेषैः तेषां प्रतिपाद्यादिभिः अस्य लोपः न भवति। कथं न भवति? सर्वात्मकत्वात् मन्त्रनाथत्वात्। तेषां मन्त्राणां तच्चित् प्रकाशसार महामन्त्र वीर्यात्मतां विना वस्तुत्वाभावात् आदिमान्त्यविहीनास्ते मंत्रा स्युः शरदर्थवत्। आदिमान्त्य रूप अर्थात अहमर्थभूत मृत्युजित मंत्रस्य तत्र सर्वात्म मंत्रवीर्यात्मत्वेन तत्र व्याप्तिः वर्तते। यदि एवं नास्ति तर्हि ते मंत्राः निरर्थकाः। शोभनम्? जी जी स्वामी। अतश्च मंत्रकोट्यो यसंख्याता व्यक्ता व्यक्ता व्यवस्थिताः सर्वास्ता सिद्धिदाः तेन आद्यन्तेन निरोधिताः। सर्वा असंख्या मंत्रकूट केवल वेद वैष्णव सौर सिद्धांत इत्यादीनि एव नहीं किंतु असंख्याता ये मंत्राणां कोटयः सन्ति। यद्वा कोटि संख्या का मंत्रकोट्यः कोटि इति कोशे कोटिः इत्यनेन इत्यस्य कोटयः विवर्तते। कोटिः अपि अर्थः कोटि संख्या अपि वर्तते। मंत्र असंख्याता मंत्राणां कोटयः व्यक्ताः अव्यक्ताः ये सर्वास्ता सिद्धिदाः ते ताः सर्वापि ते सर्वेपि मंत्राः अर्थात ताः सर्वा कोटयः सिद्धिदाः किंतु कदानीं सिद्धिदा इदानीम् आद्यन्तेन निरोधिता। आद्यः अकारः अन्त्यः मकारः। तत्र अस्य उभयथापि यस्य अर्थः सुसंगतः। आद्यन्तेन निरोधिता। द्वितीयः मंत्राणां हृदयतः यदि नादादिभिः नादान्त द्वादशान्त पर्यन्तस्य नादेन यदि निरोधिताः नियन्त्रिता नियमिताः तर्हि एव ते सिद्धिदा अन्यथा नहीं। एतत् सम्पुट योगेन जप्ता सिद्धफलप्रदाः तदर्थं तव शुश्रूणि स्नेहेन प्रकटीकृताः रहस्यं परमं सत्यं यच्च एतच्च यत् ईदृक् परम रहस्यम् अतः अनाख्येयं यस्य कस्यचित्। रहस्यं किमासीत्? यत् वेद शैव गारुड़ इत्यादि मंत्राणाम् अपि तद्बुद्ध्या यदि मृत्युजित मंत्रस्य एव तत्तद्बुद्ध्या यदि जपः ध्यानादिकं क्रियेत चेत् तत्र व्याप्त्या अनुरूपं फलं भवति। तत् कथं भवति? सर्वसर्वात्मकत्वात्। सर्वसर्वात्मकत्वं किम् इति प्रोक्तं
तो अनेक कोटीनां मन्त्राणाम् अनेक कोटीनामपि सिद्धिः तेषां सिद्धिदातृत्वं भवति यदि आदिमान्त्य निरोधिताः सन्ति। एतत् सम्पुटयोगेन जप्ताः ते सिद्धाः भवन्ति इति रहस्यं भगवान् नेत्रनाथः पार्वत्यै समुपदिशति। तदर्थं तव श्रोणी स्नेहेन प्रकटीकृतं रहस्यं परमं सत्यम् अनाख्येयं यस्य कस्यचित्, ये कस्यचित् अपि ये गोपनीयं सर्वथा गोपनीय। परिवारापेक्षया सर्वेषां ये मंत्राणां परिवाराः सन्ति अनंत कोटि मंत्र ये 14 कोटि एकैकस्य आम्नायस्य कतिचित् कोटि मंत्राः भवन्ति। आम्नाय रहस्यम् इति नामधेयः ग्रन्थः वर्तते, श्रीविद्यापीठेऽपि वर्तते। तस्मिन् आम्नाये सहस्रशः कोटयः सन्ति मंत्राणां। तान् आहत्य असंख्याताः भवन्ति परिवारापेक्षया। एकैकस्य मन्त्रस्य परिवाराः सन्ति, तत्परिवारादीनां आहत्य अनन्ताः भवन्ति, असंख्याताः भवन्ति। ते व्यक्ता अव्यक्ता सकला निष्कला आद्यन्त इति सृष्टिं तु सम्पुटीकृत्य इत्याम्नाय नीत्या तदैव महामन्त्रवीर्यात्मक चिद्धाम आदिभूतं स्वभित्तो मन्त्रचक्रम् उन्मील्य चित्प्रकाशेनैव आच्छुरयति प्रकाशयति इति अयमत्र वीर्य प्राधान्येन निरोधार्थो विवक्षितः सम्पुटीकारस्तु मंत्रपाठयुक्त्या। एतत् च यच्च ईदृक् परम रहस्यं मतः अनाख्येयम् अनावृत्ति भेदना वासना कलंकस्य यतः गुप्तः सुसिद्धो देवी प्रकटः सिद्धिः भवेत्। मंत्राणां नामतः अपि मंत्राः किं भवन्ति? गुप्त परिभाषणात्। मद्रि मननत्राण धर्मात् गुप्त परिभाषणादि रूपत्वात् मंत्राणां गुप्तः सुसिद्धितो देवी। मंत्र यदि गुप्तः तर्हि सिद्धः भवति, यदि प्रकटितः तर्हि सिद्धिहानिर्भवति। शोभना सिद्धिर्मुक्तिः सिद्धिर्मुक्ति पर्यवसाना भुक्ति। शोभना सिद्धिर्मुक्ति पर्यवसाना भुक्तिः। तस्मात् सुगुप्तः कर्तव्यः। तो सिद्धिः नाम सिद्धि मुक्ति पर्यवसाना या भुक्ति भोगः भवति सा शोभना। तस्मात् सुगुप्तः कर्तव्यः। संप्रदायो मुखागमः। संप्रदायमुखात् एवम् आगच्छति यत् मुखात् परशक्त्यात्मनो वक्त्रादागमः प्रसरणं यस्य सोऽयम्। अत्र उभयोः गुरुशिष्यपदे स्थित्वा एक एव सदाशिव इत्यादि रीत्या अत्रापि मुखात् अत्र प्रसंगात् शिवयोः संवादात्मकः प्रसंगः वर्तते। अतएव परशक्त्यात्मनो वक्त्रात् प्रसरणं यस्य मंत्रस्य तस्य रहस्य मंत्रस्य तीव्रतम शक्तिपातं विचार्य तद्वते दीयते। अत्र तस्यैव प्रसंगः आगतः। नादान्ताय इति नादान्तैः न अदान्तः इति श्रावयेत् इति श्रावणीयोऽयम्। न अदान्तः नादान्तैः अत्र नादान्तैः नादान्तः तीव्रतम शक्तिपातेन यः नादान्त शक्ति समनि उन्मनि भूमिकासु प्रावेशितः शिष्यः तस्मै दीयते। व्याख्यात रहस्यात्मा सम्यक् तीव्रतम शक्तिपातं विचार्य तद्वते दीयत इति संप्रदायोऽयं सुष्ठुगुप्तः स्वविश्रान्तः कर्तव्य इति शिवम्। कस्मैचित् अपि न दातव्यम् इति। नो चेत् यदि उपांशुना वैखर्यां दीयते तर्हि कश्चित् अन्यः नूनं श्रोष्यति। कथं? षट्करणे भिद्यते वार्ता इति भवति। आद्यन्त स्फुरणात्मक वीर्य रुचिर श्रीमंत्र राजोंभितं स्वस्मिन् धाम्नि विधाय शंबरकुलं तत्तुल्यं वीर्यं स्फुरत् नानाग्रह क्रम केलीमभितो निर्वाहयात् शांकरं नेत्रं नौमि समग्र शक्ति परमानंदमूर्तैर्वणम्। चतुर्दशोऽधिकारः अनया आज्ञया समाप्यते। आद्यन्त स्फुरणात्म वीर्य रुचिर आद्यन्त स्फुरणम् आदिः अकारः अन्त्यः मकारः
तत् तत् तद्बुद्ध्या अहमर्थरीत्या यत् अहम आद्यंत स्फुरणात्मक वीर्यं यस्य सः कीदृशं वीर्यं रुचिरं रुचिकरं मनोहरम् आनन्दरूपं तेन मंत्रराजेन राजस्य उम्भितम् उम्भितं राजोम्भितं श्रीमंत्र राजोंभितम श्रीमंतराज उम्भितम् एव पाठः उम्भितम प्रकाशितम उत्तम्भितम् उद्भूतम मंत्रराजोत्तम्भितं स्वस्मिन् धाम्नि विधाय शंबरकुलं शंबर मंत्र कश्चित् शंबरकुलं भवति मंत्राणां तत्तुल्यवीर्यं स्फुरत् शंबर मंत्र शंबर इत्यादि मंत्राणां यत् कुलं भवति तं कुलं स्वधाम्नि विधाय संस्थाप्य तत्तुल्यवीर्यं स्फुरत् नानानुग्रह कर्मकेलिमभितो यत् शांकरं नेत्रम अर्थात ये नेत्र तंत्रम भगवतः शांकरं नेत्रम चिन्नेत्रनाथः यत् नाना अनुग्रह कर्म रूपी केलिं क्रीडां क्रीडत्वेन एवं इति वा यस्य संवित्तिः क्रीडत्वेन अखिलं जगत् इत्यादिवत् तत्तु जीवन्मुक्तस्य कृते प्रोक्तं, किन्तु अत्र साक्षात् शंकर एव ताम अनुग्रह केलिम अभितो निर्वाहयत् यत् शांकरं नेत्रं तं नौमि। ईदृशं शांकरं नेत्रं समग्र शक्ति परमानंदमूर्तैः उल्बणम् उच्छितं यद्वा अवष्टब्धम् उल्बणं भवति बंधनकरं शक्ति परमानंद रूप अमृतैः उल्बणं निबद्धं तं नेत्रनाथं संपृक्तं वा तम नेत्रनाथम नौमि इति नेत्रतंत्रे महामहेश्वराचार्य श्री क्षेमराज विरचित नेत्रोद्यूते चतुर्दशोऽध्यायः। श्रीचरणः अत्र शंबरकुलम् इति शंबरनाम मंत्राणां कश्चित् कुलं भवति, मंत्रकुलं भवति। अत्र हिंदी व्याख्यायां धार्मिक अनुष्ठान या संस्कार समूह या वैभव इति व्याख्यायां वर्तते। धार्मिक अनुष्ठान या संस्कार समूह का या वैभव, धार्मिक अनुष्ठान या संस्कार समूह या वैभव शांबर कुलम इति शांबर समूह शंबर कुलं शंबरः कश्चित् मंत्राणां कुलं भवति वर्तते। शंबर इत्यादि मंत्राणाम् अभिधानं तेषां मंत्राणाम् अभिधानं कुलं शंबरकुलं स्वस्मिन् धाम्नि विधाय शंबरकुलं तत् सर्वं शंबरकुलं मंत्राणां कुलं स्वस्मिन् विधाय स्वस्मिन् संस्थाप्य तत्तुल्यवीर्यं स्मरत्। अत्र आद्यन्त स्फुरणात्मक यत् मंत्रराजेन उम्भितं शंबरकुलं स्वस्मिन् संस्थाप्य शंबरकुलं शंबरस्य मंत्राणां कुलं स्वस्मिन् प्रविलाप्य तत्तुल्यवीर्यं स्फुरत्। तत् स्वयं तादात्म्येन तत्तुल्यवीर्यं स्वयं भूत्वा शंबराणां पुरा वैदादि क्रमे तत्रापि शंबर इति प्रोक्तम्। नाना अनुग्रह कर्म केलिमभितो एवं मंत्रजालस्य नानाविधान् मंत्रान् स्वस्मिन् संस्थाप्य अहमर्थमात्रं स्फुरन् तत्तुल्यवीर्यं तदरूपं सर्वेषां वेद वैष्णव गारुड इत्यादीनां तत्तत् तुल्यवीर्यं संस्फुरन् नानानुग्रह कर्म कुर्वाणः निर्वाहयन् शांकरं नेत्रं नौमि। समग्र शक्ति परमानंदैः आनंदामृतैः उल्बणम् उपरुम्भितं निबद्धम् अवष्टब्धं वा तादृशं शंकरं नेत्रं नौमि। शंबरः इत्यस्य मंत्राणां कुलं भवति। शंबरजाल इति भवति मंत्राणां मंत्रसिद्धानां शंबरजाल इति भवति। शंबरजाल स्वस्मिन् धाम्नि विधाय शंबरकुलं
तत्तुल्यवीर्यं स्वीये सम्पूर्णमन्त्रस्य यत् विस्तरः वर्तते, जालं वर्तते, सर्वं जालं कुलानाम् अनन्तानन्तकोटिमन्त्राणां जालं स्वस्मिन् प्रविलाप्य केवलम् अहमर्थ आदिमान्त्य मन्त्रवीर्यात्मकत्वेन स्थितः यः मन्त्रनाथः लोकानाम् अनुग्रहः करोति, स्वपरमानन्दरूपी शक्त्या संबलितः अवष्टब्धः सः शक्ति परमानन्दामृतैः अवष्टब्धः तं नेत्रनाथं नमः। सर्वसर्वात्म विलसत् स्फार संवित् स्फुरारुणं रक्षोघ्नं सर्वरक्षाकृत शार्वं नेत्रम् उपास्महे। शंबरजाल कश्चित् माया शंबर तंत्रं वर्तते। चतुष्षष्टि तंत्रेषु शंबरजाल तंत्र इति नामधेय कश्चित् कुलं वर्तते। सर्वसर्वात्म विलसत् स्फार संवित् स्फुरारुणं यत् सर्वसर्वात्मकं यत् पदम् आगतं चतुर्दशमे अध्याये यत् सर्वसर्वात्मकं यत् पदम् आगतं मंत्राणां तमेव अत्र किं संबंधेन अध्याय संबंधेन तं पुनः तस्य पुनः आवृत्तिः क्रियते। सर्वसर्वात्म विलसत् स्फार संवित् स्फुरारुणं रक्षोघ्नं सर्वरक्षाकृत शार्वं नेत्रम् उपास्महे। तो मुख्यतः अस्य पुरा राजरक्षा इत्यादिषु अस्य मन्त्रस्य विनियोगः प्रोक्तमासीत्। तादृशं रक्षोघ्नं सर्वरक्षाकृत शार्वं नेत्रम् उपास्महे। एवं निर्णीतमाहात्म्यस्य मन्त्रराजस्य रक्षाहेतुतामपि निर्णेतुं श्रीभगवान् आह। एतावता मन्त्रराजस्य निर्णीतमाहात्म्यम्। अत्र मन्त्रदृशापि शंबरादिकुलानाम् अनन्तकोटिमन्त्राणाम् अस्मिन् मन्त्रे समावेशः भवति इत्यपि भङ्ग्या सूच्यते। तं निर्णेतुं श्रीभगवानुवाच अतः परं प्रवक्ष्यामि रक्षाकरो यथा मन्त्रनाथो सर्वरक्षाकरो यथा मन्त्रनाथो महोग्रञ्च धूपं रक्षोघ्नचोदितम्। ये तत्र धूपादि निर्माणं भवति, धूपेन तेन सर्वरक्षा भवति। यथा येन होमादि प्रकारेण महोग्रं सर्वोपद्रवनाशमनं धूपं तथा रक्षोघ्नतया चोदितं रक्षोघ्नशब्दवाच्यं वस्तु प्रवक्ष्यामि। उपलक्षणं चैतत् पुष्पादैः। तत् पुष्पादिभिरपि रक्षा भवति, तस्य अग्रे निरूपणं भविष्यति। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विगतविधभूषं दक्षिणामूर्तिमीडे प्रज्ञामेधादि सिद्धिदायिने मायिने नमः। कृष्णन महाभाग लक्ष्मी तंत्रम और मालिनी विजय तंत्रम डाउनलोड कृत्वा सर्वेषां कृते अपलोड क्रियतां सर्वेषाम् अस्मिन् वाट्सएप मध्ये। आदौ लक्ष्मीतन्त्रं नेत्रतन्त्रम् इत्यस्य भविष्यति। नेत्रतन्त्रम् अर्धात् अधिकं जातं। नेत्रतन्त्रं समाप्य तदनन्तरं वयं मालिनी विजय वार्तिकं तन्त्रं वा अध्येष्यामः। लक्ष्मीतन्त्रम् अध्येष्यामः। यस्य इच्छा वर्तते स लक्ष्मीतन्त्रं पठतु, नो चेत् सदैव अवकाशः। यदि समयः वर्तते तर्हि अधीयतां, न वर्तते तर्हि किमपि न शक्यते। तो अस्य यथा अनन्ता वै वेदाः तथैव आगमस्यपि कश्चित् अन्तः। अष्टमी इदानीम् आरब्धा न वा? अष्टमी वर्तते स्वामी। अष्टमी इदानीं वर्तते। इदानीं वर्तते। अच्छा,
सूर्योदयात् किञ्चित् कालानन्तरम् अष्टमी तिथिरारम्भः। अच्छा, अर्धघटिका कदानीं भविष्यति, कस्मिन् समयम् आरभ्य? अर्धघटिकाम् इत्यहं न जानामि, न पठितम्। श्रवणं जी जी भवता यया कयापि रीत्या जी चैत्रप्रतिपदायाम् इदानीं तु एकम् अर्धविंशत्यधिकानि दिनानि सन्ति।